ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वा अनुषन्दधामि भगवद्गीते भवद्वेशिणीं वसुदेवासुतं देवं कंसचाणोरमर्दनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरुम् अथ एकादशोऽध्यायः अर्जुन सखेति मत्वा प्रसभम् यदुक्तम् हे कृष्ण हे जादव हे सखेति अजानता महिमानम् तवेदम् मया प्रमादत् प्रणयेन वापि यच्चावहाशार्तमसत्कृतोऽसि विहारसजासन भोजनीषु एकोऽप्यच्युत तत् समक्षम् तत्क्षामये त्वामहमे प्रमेयम् लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गदीयं न तत्समत्सभ्यधिको कुतन्य लोकत्रयेप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामीश पीतेव पुत्रस्य सखेव सखुः प्रियप्रियार्षि देव सोडुम् अदृष्टपूर्वम् हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितम् मनोमि तदेव मे, मे दर्शय देवरूपम् रसीदेवेश जगन्निवास किरीटिनम् गतिनं चक्रहस्तम् इच्छामि त्वम् द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रवाहो भव विश्वमूर्ति श्रीभगवानुवाच मया प्रसन्नेन परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यम् यन्मे तदन्येन न दृष्टपूर्वं न वेदजज्ञैर्ध्यनननैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपशक्यहं निलोके द्रष्टुं तदन्येन कुरु प्रवीर माते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिममेदम् व्यापेतभिप्रीतमना पुनस्तं त्वदेव मे रूपमिदं प्रपश्य सञ्जाय उवाच इत्त्वार्जुनं वासुदेवस्तथोक्त्वा स्वकंरूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं। भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुनोवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः श्रीभगवान् सुदुर्दर्शमिदं रूपं दृष्टवानसि जन्मम देवा अपस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्जया शक्त्य एवंविध द्रष्टुं दृष्टवान् सी मां यथा भक्त्या तनन्यया शक्त्या अहमेव विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुञ्च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तसङ्गवर्जितः मत निर्वैरः सर्वभूतेषु यश मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगनाम एकादशोऽध्यायः वसुदेवाशु देवं कंसचाणोरमर्दनं देवके कृष्णं वन्दे जगद्गुरुं मूकं करोति वाचालं पङ्गुङ्गलङ्घायते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु जय श्री गुरु महाराज जी के जय जय महामाई के जय जय स्वामी जी महाराज जी के जय जय रघुवीर शीतला गंगा माय के जय

प्रणमि तुमारे वारं वार्ति श्रीरा শান্তির তরে সর্ব ধর্ম বিগ্রহ ধরে সকল জাতির শান্তির দরে সর্বধর্ম যুগের ধর্ম নিখিল বিশ্বে কর প্রচার সংঘ মরতে শ্রীরাম কৃষ্ণ প্রণমিত মারে তব মিয় বারতা বিবেকানন্দে দিয় ভার শঙ্ভ গুরু অন্তরে বসি করিতে তুমি জীব উদ্ধার বিতরিতে তবো আমি অবরতা বিবেকানন্দে গুরু অন্তরে বসি করিতেছ তুমি জীবদ্ধ হে যোগ দেবতা মঙ্গল

शांति शांति हरि ओं तत्सत् श्रीरामारणमस्त